श्री आञ्जनेय नवरत्नमाला स्तोत्रम् माणिक्यं ततो रावणनीताय सीताय शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पति मुत्यं यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव श्रुतिर्मति धृतिर्दाक्ष्यं सकर्मसु नासीदति प्रवालम् अनिर्वेदा श्रियो मूलम् अनिर्वेदा परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः मरकतम् नमोऽस्तु रामाय सलक्षणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्र यमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः पुष्यरागम् प्रियान्न सम्भवे दुःखम् अप्रियादधिकं भयम् ताभ्यं हि ये वियुज्यन्ते नमस्तेषां महात्मनाम् नीरकम् रामा कमलपत्राक्षा सर्वसत्त्वमनोहरः रूपा दाक्षिण्यसम्पन्ना प्रसूतो जनकात्मजे इन्द्रनीलम् जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः गोमेदिकम् यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्यैकपत्नीत्वं शीतो भव हनूमतः वैडूर्यं निवृत्तवनवासं तं त्वया सार्धामरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् इति श्री आञ्जनेय नवरत्नमाला स्तोत्रं सम्पूर्णम्।